ஸ்ரீ மாத்ரே நமக ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று மாசி மாத பௌர்ணமி நன்னாள் லலிதா ஜெயந்தி ஒவ்வொரு ஆண்டும் ஆக மாத பௌர்ணமி தேதியில் மகா பூர்ணிமா என்ற மங்களகரமான விரதத்துடன் கொண்டாடப்படுகிறது இந்த லலிதா ஜெயந்தி இந்த நாளில்தான் மாதா லலிதை மகா திரிபுர சுந்தரியாக சிதக்னி கொண்ட தழிலிருந்து தோன்றினாள் அன்னை ஆவிர் பவித்த தினம் என்று லலிதா தேவி தசமகா வித்யாக்களில் ஒருவள் மேலும் திரிபுர சுந்தரி என்றும் ஷோடசி தேவி என்றும் அழைக்கப்படுகிறார் பராசக்தியின் மகா சோடசி எனும் லலிதையின் திரிபுர சுந்தரி வடிவமானது திருமாலின் அவதாரங்களில் ஒன்றான ஸ்ரீ அவதாரத்திற்கு இணையாகவும் நவகிரகங்களில் சூரியனின் தோஷங்களை போக்குவதாகவும் போற்றப்படுகிறது இந்த நன்னாளில் நாம் சர்வ தரவல்ல ஸ்ரீ லலிதா திரிபுர சுந்தரியின் நூத்தி எட்டு திவ்ய நாமங்களை கொண்ட ஸ்ரீ லலிதா அஷ்டோத்திர சதநாம திவ்ய ஸ்தோத்திரம் ஸ்ரீ லலிதா புஷ்பாஞ்சலி ஸ்தோத்திரம் மற்றும் ஸ்ரீ லலிதாம்பா நீராஞ்சனம் சொல்லலாம் இந்த ஸ்ரீ லலிதாம்பிகையின் நூத்தி எட்டு திவ்ய நாமங்களை கொண்ட இந்த ஸ்தோத்திரத்தை சொல்வதால் கேட்பதால் ஒருவர் சகல ஐஸ்வர்யங்களையும் பெற்று நோய் இல்லாத ஆரோக்கியமான வாழ்வை பெறுகிறார்கள் இந்த மந்திரத்தை தினமும் சொல்லும் மனிதன் தனது நியாயமான ஆசைகள் கோரிக்கைகள் அனைத்தையும் அடைகிறான் அவன் பல பிறவிகளில் செய்த பாபங்கள் அழிகிறது அத்துடன் சொல்பவர்களுக்கு இன்பத்தையும் முடிவில் மோட்சத்தையும் தருகிறது அப்படின்னு இந்த ஸ்தோத்திரத்தோட பல சொல்றது லலிதையின் இந்த மூன்று ஸ்தோத்திரங்களுமே மிக மிக சக்தி வாய்ந்த

शिवोत्सवा शिवरसा शिव दिव्य शिखामणिः शिवपूर्णा शिव गणा शिवस्ता शिववल्लभा शिवाभिन्ना शिवार्धाङ्गी शिवा दीना शिवङ्करि शिवनाम जपासक्ता शिव सान्निध्यकारिणि शिव शक्ति शिवाध्यक्षा शिवकामेश्वरि शिवा शिवयोगीश्वरि देवी शिवाज्ञावशवर्तिनी वशवर्तिनी शिवविद्या शिव पञ्चाक्षरप्रिया शिवसौभाग्यसम्पन्ना शिव कैङ्कर्यकारिणी शिवकस्ता शिवासक् शिवकैवल्यदायिनी शिवक्रीडा शिवनिधि शिवाश्रयसमन्विता शिवलीला शिवकला शिवकान्ता शिवप्रदा शिवश्री ललिता देवी शिवस्य नयनामृता शिवचिन्ता मणिपदा शिवस्य हृदयोज्ज्वला शिवोत्तमा शिवाकारा शिवकामप्रपूरिणी शिवलिङ्गार्चनपरा शिवालिङ्गनकौतुकी शिवालिङ्गन कौतुकी शिवलोकनिवासिनी शिवकैलासनगरस्वामिनी शिवरञ्जिनी शिवस्याहोपुरुषिका शिवसङ्कल्पपूरका शिवसौन्दर्य शिवसौभाग्यदायिनी शिवशब्दैकनिरता शिवध्यानपरायणा शिव you जनप्रिया शिवानुग्रह सम्पूर्णा शिवानन्दरसार्नवा शिवप्रकाश सन्तुष्टा शिव शैल कुमारिका शिवास्य पङ्कजकाबा शिवा तप्पुरवासिनी शिव तु कलिका शिव पुण्यपरम्परा सन्तृप्ता शिव शिवभक्त शिवज्ञानप्रदा शिवविलासिनी शिव मोहनकरी शिवसाम्राज्यशालिनी शिव साक्षात् ब्रह्म विद्या शिव ताण्डवसाक्षिणि शिवागमार्थ तत्त्वज्ञा शिवात्मिका शिवकार्यैक चतुरा शिवशास्त्रप्रवर्तका शिवप्रसाद जननि शिवस्य हितकारिणि शिवोज्ज्वला शिव ज्योतिः शिव भोगसुकङ्करी शिवस्य नित्यतरुणि शिव कल्पक कवल्लरी शिव बिल्वार्चनकरी शिव भक्तार्तिभञ्जनी शिवाक्षिकुमुद ज्योत्स्ना शिव श्रीकरुणाकरा शिवानन्द सुधापूर्णा शिवभाग्याब्धिचन्द्रिका शिवशक्त्यैक ललिता शिव शिवप्रेम महारत्नकाठिन्यकलशस्तनी शिवलालितलाक्षार्द्रचरणाम्बुज कोमला शिवचित्तैकहरणव्यालोलगणवेणिका शिवाभीष्टप्रदान शिवेतरमहातापनिर्मूलामृतवर्षिणी शिवयोगीन्द्र शिवसम्पूर्णविमलज्ञानग्धाब्धिशायिनी शिवभक्ताग्रगण्येश विष्णुब्रह्मेन्द्रवन्दिता शिव मायासमाक्रान्तमखिषासुरमर्दिनि शिवदत्त बलोन्मत्तशुम्भाद्यसुरनाशिनि शिव द्विजार्भकस्तन्यज्ञानक्षीरप्रदायिनि शिवातिप्रियभक्तादिनन्दिभृङ्गिरिटिस्तुता शिवानलसमुद्भूतभस्मोद्दूलितविग्रहा शिवज्ञानाब्धिपारज्ञमहात्रिपुरसुन्दरी इत्येतं ललितानाम्नामष्टोत्तरशतं मुने अनेकजन्म ललिताप्रीतिदायकं सर्वैश्वर्यप्रदं सर्वैश्वर्यप्रदम् नृणामादिव्याधिनिवारणं यो मर्त्यः पठते सर्वान् कामान् अवाप्नुयात् श्री ललितोपाख्यानि स्तोत्रखण्डे स्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः श्रीललिता पुष्पाञ्जलिस्तोत्रम् श्रीगणेशाय नमः श्री त्रिपुरसुन्दर्यै नमः ॐ समस्तमुनियक्ष किं पुरुष सिद्धविद्यादर ग्रहासुरसुराप् सेविते निवृत्तिलकाम्बरा प्रकृतिशान्ति कला कलापमधुराकृते कलित एष पुष्पाञ्जलिः त्रिवेद कृतविग्रहे त्रिविद कृत्यसन्दायिनि त्रिरूप त्रिपुरमार्गसञ्चारिणि त्रिलोचनकुटुम्बिनि त्रिगुणसंविदुद्युत्पदे त्रयी त्रिपुरसुन्दरी त्रिजगदीशि पुष्पाञ्जलिः पुरन्दरजलादिपान्तककुबेरक्षोहर प्रभञ्जनधनञ्जय प्रभृतिवन्दनानन्दिते प्रवालपदपीटिकानि कटनित्यवर्ति स्वभू विरिञ्चि विहितस्तु ते विहित पुष्पाञ्जलिः गदा नति बलादहङ्कृतिरुदिति विद्या वयस्तपो सौरभकवित्वसंविन्मयी जरामरणजन्म तस्यै समा किल समीहितप्रसव भूमि तुभ्यं नमः निरावरण संविदुद्भ्रमपरास्तभेदोल्लसत् परात्परचिदेकतावरशरीरिणि स्वैरिणि रसायनतरङ्गिणि रुचितरङ्गसञ्चारिणि प्रकाम परिपूरिणि पुष्पाञ्जलिः तरङ्गयति तदनु संहरत्यापदं सुखं वितरति श्रियं परिचिनोति हन्ति द्विषः क्षिणोति दुरितानि यत्प्रणतिरम्ब तस्यै सदा शिवङ्करी शिवे पदे तुभ्यं नमः शिवे शिव सुशीतलामृततरङ्गगन्धोल्लसन् नवावरणदेवते नवनवामृतस्पन्दिनि गुरुक्रमपुरस्कृते गुणशरीरनित्योज्ज्वले षडङ्गपरिवारिते कलित पुष्पाञ्जलिः त्वमेव जननी पिता त्वमत त्वमतबन्धस्त्वं सखा त्वमायुरपरा त्वमाभरणमात्मनस्त्वं कलाः त्वमेव वपुषस्थितिस्त्वमखिला यतिस्त्वं गुरुः प्रसीद परमेश्वरी प्रणतपात्रितुव्यं नमः कञ्जासनादिसुरवृन्दलसत्किरीटकोटी प्रदर्शनसमुज्ज्वलदङ्घ्रिपीठे त्वामेवयामि शरणं विगतान्यभावं दीनं विलोकय य दीनं विलोकय य दीनं विलोकय यदार्द्रविलोकनेन श्री ललिताम्बा नीराञ्जनं श्रीगणेशाय नमः श्रीललितात्रिपुरसुन्दर्यै नमः जय देवि जय देवि जय सुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु मम हृदये जय देवि जगदम्बा जय देवि जय देवि जय सुन्दरितनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जय देवि जगदम्बा बिन्दुत्रिकोणसहितं षट्कोणं वृत्तं तदुपरि वसुदलपत्रं वर्तुलमपि द्विगुणीकृतवसुपत्रं मोहितहरचित्तं द्वारचतुष्टय निर्मितयन्त्रोपरितन्त्रं जय देवि जय देवि जय सुन्दरि तणये जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जय देवि जगदम्बा वामे कलशे पूजितपूरितमादारम् तस्मिन्नर्पितपूजितपूरितमादारम् एवम् पञ्चावर्णितकर्णितगुणसारम् देहि दुर्घटसंसारम् जय देवि जय देवि जय सुन्दरितनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु मम हृदये जयदेवि जगदम्बा कलशामृतजलपूजितनवपात्रसमेतम् नवपात्रसमेतं गणपतियोगिनी बटुकक्षेत्राधिपयुक्तम् अर्चनविधिना सहितं श्रीगुरुविधियुक्तम् तारकपण्डितविद्याभक्त्या किल दत्तं जय देवयदेविजय सुन्दरितनये जय, जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जय देवि जगदम्बा जय देव जयदेवि जयसुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु मम हृदये जय देवि जगदम्बा जय देवि जगदम्बा श्रीलिताम्बाणीराञ्जनं सम्पूर्णं श्रीगुरुभ्यो नमः